प्रियछात्राः, अष्टमाध्याये संहितायां भवतां पुनः स्वागतम्। इदानीम् अस्माभिः दशमीकण्डिकापर्यन्तं दृष्टा। इदानीम् एकादशीकण्डिका तद्विषये पश्यामः। एकादशीकण्डिकायां मन्त्रः वर्तते उपयामगृहीतोऽसि हरिरसि हार्योजनो हरिभ्यां त्वा हर्योर्धानाः स्थ सहसोमा इन्द्राय इति। अस्य पदविभागः अतः दत्तः। उपयामगृहीतः असि हरिः असि हार्योजनः हरिभ्यां त्वा हर्योः धानाः स्थ सहसोमाः इन्द्राय इति। अत्र अवगच्छन्तु मन्त्रद्वयं वर्तते विनियोगदृष्ट्या इति। अस्याम् एकादशीकण्डिकायां मन्त्रद्वयं वर्तते विनियोगदृष्ट्या। कथमिति चेत् विनियोगे पश्यन्तु। उपयामगृहीतोऽसि इत्यारभ्य हरिभ्यां त्वा इति पर्यन्तम् एकः मन्त्रः। तस्य हार्योजनग्रहणे विनियोगः। ततश्च हर्योर्धानाः इत्यारभ्य सहसोमा इन्द्राय इत्येष मन्त्रः। धानाः अर्थात् भ्रष्टयवानाम् आवपने विनियोगः इति मन्त्रद्वयं वर्तते। अस्तु, मन्त्रार्थविषये पश्यामः। उपयामगृहीतोऽसि हरिरसि हार्योजनो हरिभ्यां त्वा हर्योर्धानास्त सहसोमा इन्द्राय। द्रोणकलशे हार्योजनग्रहणम् इति श्रौतसूत्रे निर्दिष्टं वर्तते। द्रोणकलशे हार्योजनग्रहणम् उपयामगृहीतोऽसि हरिरसि इति सूत्रं वर्तते। हे ग्रह, हे सोमग्रह, त्वं हरितवर्णः असि। हरिरसि अर्थात् हरितवर्णः असि। सोमरसस्य निष्पीडने सति सचरसः हरितवर्णः दृश्यते इति तु प्रत्यक्षम्। अतः खलु इत्थं सम्बोध्यते हे सोमग्रह त्वं हरितवर्णः असि इति। अपि च त्वम् उपयामपात्रेण गृहीतश्च असि। अस्यैव विशेषणम् अग्रे उच्यते। त्वं हार्योजनः असि इति। हार्योजनो नाम अत्र अवगच्छन्तु हरि इति इन्द्राश्वयोः नाम। हरि इति इन्द्राश्वौ उच्यते। हरि अश्वौ रथे योजयति इति इन्द्रः हरियोजनः। तस्य इन्द्रस्य कृते त्वां तत्सम्बन्धि त्वां गृह्णामि इत्यर्थः। अतः त्वं हार्योजनः, तस्य इन्द्रस्य कृते त्वां गृह्णामि इत्यर्थः। हरिभ्यां गृह्णामि इत्युच्यते। हरिभ्याम् इत्युक्ते ऋक्सामाभ्यां मन्त्राभ्यां गृह्णामि इत्यर्थः। सोमयागे ऋग्यजुस्सामादि विविधाः मन्त्राः पठ्यन्ते। अतः खलु हरिभ्यां ऋक्सामाभ्यां मन्त्राभ्यां त्वामहं गृह्णामि इत्यर्थः। शतपथब्राह्मणे ऋक्सामे वै हरिः इति उक्तत्वात् हरिशब्दस्य ऋक्साम इति अर्थः श्रुतिविहितात् अर्थात् वाक्यात् गृह्यते। अथ हर्योर्धानास्थ सहसोमा इन्द्राय। धानाः नाम भ्रष्टयवाः इति। हे धानाः, सोमेन सहिताः भ्रष्टयवाः इन्द्राय भवत। इन्द्रसम्बन्धि अश्वयोः भक्षणार्थं भवत इत्यर्थः। इत्थम् अस्याः एकादशीकण्डिकायाः यः मन्त्रविषयः कः अर्थः वर्तते तद्विषये वयं ज्ञातवन्तः। अथ अग्रे द्वादशीकण्डिकां पश्यामः। द्वादशीकण्डिकायां यस्ते अश्वसनिर्भक्षो योगोऽसनिस्तस्य त इष्टयजुषः स्तुतस्तोमस्य शस्तोक्थस्योपहूतो भक्षयामि इति मन्त्रः वर्तते। अस्य पदविभागः दत्तः वर्तते। यः ते अश्वसनिः यः गोसनिः तस्य ते इष्टयजुषः स्तुतस्तोमस्य शस्तोक्थस्य उपहूतस्य उपहूतः भक्षयामि। मन्त्रेण यवान् आघ्राय उत्तरवेदौ निवपन्ति इति अस्य विनियोगः दत्तः वर्तते। यस्ते अश्वसनिरिति प्राणभक्षं भक्षयित्वा उत्तरवेदौ निवपन्ति इति श्रौतसूत्रे विनियुक्तः वर्तते। अस्तु, अस्य मन्त्रस्य अर्थविषये ज्ञास्यामः। यस्ते अश्वसनिर्भक्षो योगोऽसनिस्तस्य त इष्टयजुषस्तुतस्तोमस्य शस्तोक्थस्योपहूतो भक्षयामि। सर्वे ऋत्विजः मन्त्रेण अनेन धानाः आदाय
अवघ्राय उत्तरवेदौ क्षिपन्ति। स यव सोमरस अर्थात यव मिश्रित सोमरस तव भक्षणम् अश्वसनिः गोसनिश्च भवति। अर्थात तव भक्षणं तव आघ्राणम् अस्माकं कृते अश्वस्य दाता गवां च दाता भवसि। अर्थात अस्माकं कृते अश्वगवादीनां दानम् अनेन सम्पत्स्यते इत्यर्थः। अस्माकं गृहे तत्सर्वं भवति इत्यर्थः। इष्टयजुषः यजुर्मन्त्रेण प्रीयमाणः स्तोमेन स्तुतः शस्तेन अर्थात होत्रादि ऋत्विग्भिः शस्त्रादिना पठ्यमानः एष सोमरसः वर्तते। तादृशस्य सोमरसस्य भक्षणम् आघ्राणम् अहम् उपहूतः अनुज्ञातः सन् प्रत्येकं ऋत्विक् करोति। अतः इत्थम् उक्तं तादृशस्य सोमरसस्य भक्षणम् आघ्राणम् अहम् उपहूतः सन् अनुज्ञातः सन् करोमि इति संग्रहेण अस्य अर्थः इत्थं निगदितः। अथ त्रयोदशी कंडिकां पश्यामः। त्रयोदशी कंडिकायां देवकृतस्यैनसो वै यजनमसि मनुष्यकृतस्यैनसो वै यजनमसि पितृकृतस्यैनसो वै यजनमस्यात्मकृतस्यैनसो वै यजनमस्येनस एनसो वै यजनमसि यच्चाहम् एनो विद्वांश्चकार यच्चाविद्वांस्तस्य सर्वस्यैनसो वै यजनमसि इति। अस्य पदविभागः स्पष्टः वर्तते। अतः अत्र न दत्तः। पदविभागस्तु भवद्भिः अर्थज्ञानेन सह अपि ज्ञातुं प्रभवन्ति। अस्य विनियोगः कुत्र इत्युक्ते यूपशकलस्य आधाने विनियोगः। अर्थविषये किञ्चित् पश्यामः। देवकृतस्यैनसो वै यजनमसि। हे यूपशकल त्वं येन सह, येनः नाम पापं, येन सह पापस्य अवयजनमसि नाशकमसि। कानि तानि पापानि इत्येति क्रमेण उच्यते। यज्ञादि अकरणरूपस्य पापस्य नाशकमसि। मनुष्यकृतस्य अर्थात मनुष्येषु कृतस्य मत्कृतस्य द्रोह निन्दादि पापस्य नाशकम् असि। पुनश्च पितृकृतस्य अर्थात श्राद्धादि पितृकर्मणः अकारणरूपस्य पापस्य नाशकम् असि। आत्मनिन्दादि पापस्य नाशकम् असि। आत्मकृतस्य अर्थात आत्मनिन्दादि पापस्य नाशकम् असि। आत्मनिन्दा अपि पापं भवति। अतः तादृशस्य पापस्य नाशकमसि। यावन्ति पापानि सम्भवितानि तानि तेषां पापानां त्वं नाशकमसि। यत् मया ज्ञानपूर्वकं पापं कृतं यश्च विद्वांश्चकार अर्थात जानन् यत् पापं मया कृतं बुद्धिपूर्वकं पापं यत् कृतं तस्य नाशकमसि। यच्च अज्ञानतापूर्णम् अज्ञानवशात् यदपि अनवधानकारणात् यदपि पापं सम्भवितानि यानि पापानि तेषां सर्वेषां पापानां हे यूपशकल त्वं नाशकमसि इति अस्य अर्थः भवति। अथ चतुर्दशी कंडिकां पश्यामः। संवर्चसा पयसा सन्तनूभिरगन्महि मनसा संशिवेन त्वष्टा सुदत्रो विदधातु रायोनुमार्ष्टु तन्वो यद्विलिष्टम् इति। अस्यापि पदविभागः स्पष्टः वर्तते। अतः खलु अत्र न दत्तम्। मन्त्रस्य अर्थावगमनेनापि भवान् ज्ञातुं शक्नोति। अतः अत्र पृथक् न दत्तः। अस्य विनियोगः कुत्र इत्युक्ते चमसाभिमर्शने अस्य विनियोगः। आगच्छन्तु अर्थविषये ज्ञास्यामः। संवर्चसा पयसा सन्तनूभिः अगन्महि मनसा संशिवेन त्वष्टा सुदत्रो विदधातु रायः अनुमाष्टु तन्वो यद्विलिष्टम् इति। अनेन मन्त्रेण त्वष्टारं प्रार्थ्यते। सं वर्चसा सं पयसा सं तनूभिः अगन्महि अर्थात वयं ब्रह्मवर्चसेन पयसा क्षीरादिना समगन्महि अर्थात क्षीरादिरसेन समगन्महि। तनूभिः पुनश्च तनूभिः यज्ञकर्म अनुष्ठानक्षम शरीरावयवैः अस्माकं शरीरे यद्यदवयवं यदपि अस्ति सर्वं यज्ञानुष्ठानक्षमं भवतु। तादृश यज्ञानुष्ठानक्षम शरीरावयवैः पुनश्च शिवेन मनसा अर्थात श्रद्धा बुद्धिः अस्माकं भवेत्। तादृशी श्रद्धा बुद्धिरस्माकं भवतु इति प्रार्थ्यते। श्रद्धा बुद्ध्या च वयं समगन्महि
संगता भवेम। सुदत्रः, सुदत्रो नाम अत्र त्वष्टुः एव विशेषणम् उच्यते। शोभनदानः त्वष्टा, अतः सुदत्रः। हे त्वष्टा, अस्माकं कृते धनानि विदधातु। अस्माकं शरीरे यत् न्यूनं तत्सर्वं परिहरतु। अनुमाष्टु तन्वो यद्विलिष्टम्। अस्माकं तनु अर्थात् शरीरे यत् न्यूनमस्ति तत्सर्वं परिहरतु। अस्माकं शरीरम् अस्मदनुकूलं कृत्वा शोधयतु इति अस्य मन्त्रस्य अर्थः। अथ पञ्चदशीकण्डिकां पश्यामः। पञ्चदशीकण्डिकायां मन्त्रः इत्थं वर्तते। समिन्द्रणो मनसा नेशिगोभिः सगं सूरिभिर्मघवन् सग्गस्वस्त्या संब्रह्मणा देवकृतं यदस्ति संदेवानां सुमतौ यज्ञियानां स्वाहा। सम इन्द्र नः मनसा नेषि गोभिः सं सूरिभिः मघवन् सं स्वस्त्या सं ब्रह्मणा देवकृतं यत् अस्ति सं देवानां सुमतौ यज्ञियानां स्वाहा इति पदविभागः सामान्येन। विनियोगस्तु पंचदशी कंडिका आरभ्य नव समिष्टयजूंषि जुहोति इति विनियोगः दत्तः वर्तते। आगच्छन्तु अर्थविषये किञ्चित् पश्यामः। समिन्द्रणो मनसा नेषि गोभिः सगं सूरिभिर्मघवन् सग्गस्वस्त्या संब्रह्मणा देवकृतं यदस्ति संदेवानां सुमतौ यज्ञियानां स्वाहा। इत आरभ्य नवभिः मन्त्रैः नव आहुतिः दद्यात् इति श्रौतसूत्रे निर्दिष्टम् अस्ति। अत्र अवगच्छन्तु सम् इति उपसर्गः नेषि इति पदेन सम्बध्यते, अर्थात् सन्नेषि इति अत्र अर्थकरणं भवति। हे मघवन् इन्द्र, त्वं मनसा गोभिः, गोशब्दस्य अत्र द्विधा अर्थः महीधरभाष्ये दर्शितः। वाचा वाक् इत्यर्थः, गवादिभिः गवाधिपशुः इति द्विधा अर्थः दर्शितः। अतः खलु गोभिः वाचा गवादिभिर्वा सूरिभिः अर्थात् पंडितैः, अत्र पंडिताः के इत्युक्ते होत्रादिऋत्विजाः भवन्ति। अतः पंडितैः होत्रादिऋत्विग्भिः स्वस्त्या क्षेमेन च अस्मान् हे इन्द्र सन्नेषि, अपि च संयोजयसि, अपि च ब्रह्मणा अर्थज्ञानसहितेन वेदेन। वेदस्तावत् अनुष्ठानयोग्यः तदा एव भवति यदा अर्थज्ञानस्य प्राप्तिः भवति। अतः खलु इत्थं प्रार्थ्यते। ब्रह्मणा, ब्रह्म नाम अत्र वेदः, वेद एव ब्रह्मशब्देन अत्र उच्यते। अर्थज्ञानसहितेन वेदेन, पुनश्च यज्ञाख्यं कर्म यदस्ति यज्ञसम्बद्धानां देवानां सुमतौ अनुग्रहबुद्ध्या च संयोजयसि। एतत् सर्वं त्वत्प्रसादात् अहं प्राप्नोमि इति फलितार्थः। अतस्त्वं यतः त्वम् इत्थम् अस्मान् संयोजयसि, सर्वविधलाभेन संयोजयसि, अतः तुभ्यं इयम् आहुतिः दीयते, तुभ्यं स्वाहा इति संग्रहेण एकादशी कंडिका आरभ्य पंचदशी कंडिका पर्यन्तं संग्रहेण अर्थविषये वयं ज्ञातवन्तः। अस्तु, धन्यवादः।